रामं स्कन्धं हनुमन्तं वैनतेयं मृकोदरं शयने यस्मरे नित्यं दुःस्वप्नस्तस्य नश्यति। रामं स्कन्धं हनुमन्तं वैनतेयं मृकोदरं शयने यस्मरे नित्यं दुःस्वप्नस्तस्य नश्यति। रामं स्कन्धं हनुमन्तं वैनतेयस्मृकोदरं शयने यस्मरे नित्यं दुःस्वप्नस्तस्य नश्यति। रामं स्कन्धं हनुमन्तं वैनतेयस्मृकोदरं शयने यस्मरे नित्यं दुःस्वप्नस्तस्य नश्यति। रामं स्कन्धं हनुमन्तं वैनतेयस्मृकोदरं शयने यस्मरे नित्यं दुःस्वप्नस्तस्य नश्यति। रामं स्कन्धं हनुमन्तं वैनतेयं मृकोदरं शयने यस्मरे नित्यं दुःस्वप्नस्तस्य नश्यति। रामं स्कन्धं हनुमन्तं वैनतेयं मृकोदरं शयने यस्मरे नित्यं दुःस्वप्नस्तस्य नश्यति। रामं स्कन्धं हनुमन्तं वैनतेयं मृकोदरं शयने यस्मरे नित्यं दुःस्वप्नस्तस्य नश्यति। रामं स्कन्धं हनुमन्तं वैनतेयं मृकोदरं शयने यस्मरे नित्यं दुःस्वप्नस्तस्य नश्यति। रामं स्कन्धं हनुमन्तं वैनतेयं मृकोदरं शयने यस्मरे नित्यं दुःस्वप्नस्तस्य नश्यति। रामं स्कन्धं हनुमन्तं वैनतेयं मृकोदरं शयने यस्मरे नित्यं दुःस्वप्नस्तस्य नश्यति। रामं स्कन्धं हनुमन्तं वैनतेयं मृकोदरं शयने यस्मरे नित्यं दुःस्वप्नस्तस्य नश्यति। रामं स्कन्धं हनुमन्तं वैनतेयं मृकोदरं शयने यस्मरे नित्यं